गणेशाय नमः। अस्य श्री सुब्रह्मण्य पंचादशाक्षर महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सुब्रह्मण्यो देवता। ॐ श्रीं ह्रीं क्लीं इति बीजं शरवणभव इति शक्तिः। ॐ ऐं ईं नं लं स्तौः इति कीलकं श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः ॐ श्रीं ह्रीं क्लीं अंगुष्ठाभ्यां नमः। ॐ ऐं ईं नं लं स्तौः तर्जनीभ्यां नमः। शरवणभवमध्यमाभ्यां नमः। ॐ श्रीं ह्रीं क्लीं अनामिकाभ्यां नमः। ऐं ईं नं लं स्तौः कनिष्ठिकाभ्यां नमः। शरवणभवकरतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ॐ श्रीं ह्रीं क्लीं हृदयाय नमः। ॐ ऐं ईं नं लं स्तौः शिरसे स्वाहा। शरवणभवशिखायै वषट् ॐ श्रीं ह्रीं क्लीं कवचाय हुं। ऐं ईं नं लं स्तौः नेत्रत्रयाय वौषट्। शरवणभव अस्त्राय फट्। ॐ भूर्भुवस्वरों इति दिग्बन्धः। ध्यानं सिन्दूरारुणमिन्दुपद्मजैः षड्भिर्मुखैर्भासितं कारुण्यामृतपूरसुन्दरतरैर्भान्तं द्विषल्लोचनैः बिभ्राणं वरमब्जयुग्ममभयं शक्तिद्वयं कार्मुकं खड्गं चर्मवसत्कमङ्कुशगदे वल्लीशमीक्षे हृदि। लं पृथिव्यात्मने गन्धं समर्पयामि। आकाशात्मने पुष्पैः पूजयामि। यं वाह्यात्मने धूपमाग्रापयामि। रं अग्न्यात्मने दीपं दर्शयामि। वं अमृतात्मने अमृतं निवेदयामि। तं सर्वात्मने सर्वोपचारपूजां समर्पयामि। ॐ ह्रीं ऐं क्लीं ॐ स्मौं शरवणभव। ॐ ह्रीं ऐं क्लीं ॐ स्मौं शरवणभव। ॐ ह्रीं ऐं क्लीं ॐ स्मौं शरवणभव। जपान्ते पुनर्दयाध्यं जपा समर्पणम् इति श्री सुब्रह्मण्य पंचदशाक्षरमन्त्रम्। ॐ श्रीं गणेशाय नमः। अस्य श्री सुब्रह्मण्य पंचादशाक्षर महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सुब्रह्मण्यो देवता। ॐ श्रीं ह्रीं क्लीं इति बीजं शरवणभव इति शक्तिः। ॐ ऐं ईं नं लं स्तौः इति कीलकं श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः ॐ श्रीं ह्रीं क्लीं अंगुष्ठाभ्यां नमः। ॐ ऐं ईं नं लं स्तौः तर्जनीभ्यां नमः।
शरवणभवमध्यमाभ्यां नमः। ॐ श्रीं ह्रीं क्लीं अनामिकाभ्यां नमः। ऐं ईं नं लं सौः कनिष्ठिकाभ्यां नमः। शरवणभवकरतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ श्रीं ह्रीं क्लीं हृदयाय नमः। ॐ ऐं ईं नं लं सौः शिरसे स्वाहा। शरवणभवशिखायै वषट्। ॐ श्रीं ह्रीं क्लीं कवचाय हुं। ऐं ईं नं लं सौः नेत्रत्रयाय वौषट्। शरवणभव अस्त्राय फट्। ॐ भूर्भुवस्वरोम् इति दिग्बन्धः। ध्यानं सिन्दूरारुणमिन्दुपद्मजैः षड्भिर्मुखैर्भासितं कारुण्यामृतपूरसुन्दरतरैर्भान्तं द्विषल्लोचनैः बिभ्राणं वरमब्जयुग्ममभयं शक्तिद्वयं कार्मुकं खड्गं चर्मवसत्कमङ्कुशगदे वल्लीशमीक्षे हृदि। लं पृथिव्यात्मने गन्धं समर्पयामि। हम् आकाशात्मने पुष्पैः पूजयामि। यं वाह्यात्मने धूपमाग्रापयामि। रम् अग्न्यात्मने दीपं दर्शयामि। वम् अमृतात्मने अमृतं निवेदयामि। तं सर्वात्मने सर्वोपचारपूजान् समर्पयामि। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। जपान्ते पुनर्दयाध्यन् जपा समर्पणम् इति श्री सुब्रह्मण्य पंचदशाक्षरमन्त्रम्। ॐ श्रीं गणेशाय नमः। अस्य श्री सुब्रह्मण्य पंचादशाक्षर महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सुब्रह्मण्यो देवता। ॐ श्रीं ह्रीं क्लीं इति बीजं शरवणभव इति शक्तिः। ॐ ऐं ईं नं लं सौः इति कीलकं श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः। ॐ श्रीं ह्रीं क्लीं अंगुष्ठाभ्यां नमः। ॐ ऐं ईं नं लं सौः तर्जनीभ्यां नमः। शरवणभवमध्यमाभ्यां नमः। ॐ श्रीं ह्रीं क्लीं अनामिकाभ्यां नमः। ऐं ईं नं लं सौः कनिष्ठिकाभ्यां नमः। शरवणभवकरतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः। ॐ श्रीं ह्रीं क्लीं हृदयाय नमः। ॐ ऐं ईं नं लं सौः शिरसे स्वाहा। शरवणभवशिखायै वषट्। ॐ श्रीं ह्रीं क्लीं कवचाय हुं। ऐं ईं नं लं सौः
नेत्रत्रयाय वौषट् शरवणभव अस्त्राय फट्। ॐ भूर्भुवस्वरोम् इति दिग्बन्धः। ध्यानं सिन्दूरारुणमिन्दुपद्मजैः षड्भिर्मुखैर्भासितं कारुण्यामृतपूरसुन्दरतरैर्भान्तं द्विषल्लोचनैः बिभ्राणं वरमब्जयुग्ममभयं शक्तिद्वयं कार्मुकं खड्गं चर्मवसत्कमङ्कुशगदे वल्लीशमीक्षे हृदि। लं पृथिव्यात्मने गन्धं समर्पयामि। हम् आकाशात्मने पुष्पैः पूजयामि। यं वाह्यात्मने धूपमाग्रापयामि। रं अग्न्यात्मने दीपं दर्शयामि। वं अमृतात्मने अमृतं निवेदयामि। तं सर्वात्मने सर्वोपचारपूजान् समर्पयामि। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। जपान्ते पुनरुदयाद्यन् जपा समर्पणम् इति श्री सुब्रह्मण्य पंचदशाक्षरमन्त्रम्। ॐ श्रीं गणेशाय नमः। अस्य श्री सुब्रह्मण्य पंचादशाक्षर महामन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः श्री सुब्रह्मण्यो देवता। ॐ श्रीं ह्रीं क्लीं इति बीजं शरवणभव इति शक्तिः। ॐ ऐं ईं नं लं सौः इति कीलकं श्री सुब्रह्मण्य प्रसाद सिद्ध्यर्थे जपे विनियोगः। करन्यासः ॐ श्रीं ह्रीं क्लीं अंगुष्ठाभ्यां नमः। ॐ ऐं ईं नं लं सौः तर्जनीभ्यां नमः। शरवणभव मध्यमाभ्यां नमः। ॐ श्रीं ह्रीं क्लीं अनामिकाभ्यां नमः। ऐं ईं नं लं सौः कनिष्ठिकाभ्यां नमः। शरवणभव करतलकरपृष्ठाभ्यां नमः। अङ्गन्यासः ॐ श्रीं ह्रीं क्लीं हृदयाय नमः। ॐ ऐं ईं नं लं सौः शिरसे स्वाहा। शरवणभवशिखायै वषट्। ॐ श्रीं ह्रीं क्लीं कवचाय हुं। ऐं ईं नं लं सौः नेत्रत्रयाय वौषट् शरवणभव अस्त्राय फट्। ॐ भूर्भुवस्वरोम् इति दिग्बन्धः। ध्यानं सिन्दूरारुणमिन्दुपद्मजैः षड्भिर्मुखैर्भासितं कारुण्यामृतपूरसुन्दरतरैर्भान्तं द्विषल्लोचनैः बिभ्राणं वरमब्जयुग्ममभयं शक्तिद्वयं कार्मुकं खड्गं चर्मवसत्कमङ्कुशगदे वल्लीशमीक्षे हृदि। लं पृथिव्यात्मने गन्धं समर्पयामि। हम् आकाशात्मने पुष्पैः पूजयामि। यं वाह्यात्मने धूपमाग्रापयामि। रं अग्न्यात्मने दीपं दर्शयामि। वं अमृतात्मने अमृतं निवेदयामि।
तं सर्वात्मने सर्वोपचारपूजान् समर्पयामि। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। ॐ ह्रीं ऐं क्लीं ॐ सौं शरवणभव। जपान्ते पुनर्दयाध्यन् जपा समर्पणम् इति श्री सुब्रह्मण्य 15 मंत्रम्।